सर्वभूतानां हृत्येशे अर्जुन तिष्ठति धाम्यन् सर्वभूतानि यन्त्रारूढानि मायया तम् एव शरणम् शेषेण यथा इच्छसि तथा कुरु सर्वगूह्यतमम् वक्ष्यामि ते हितम् मन्मना भव मद्भक्ताः मद्याजीवाम् नमस्कुरु माम् एव एष्यासि सत्यम् धर्मान् परित्यज्य मामेकम् शरणं व्रज अहं त्वां सर्वपापेभ्यः मोक्षिष्यामि मा शुचाः तेना अत स्काय न भक्ताय कदाचन न च अश्रुश्रवे वाक्यम् न च मां यः अभ्यसूयति यः इमं परमं गुह्यम् मद्भक्तेषु अभिधास्यति भक्तिं मयि परां कृत्वा मामेव येष्यति असंशयः न च तस्मात् मनुष्येषु कश्चित् मे भविता न च मे तस्मात् अन्यः प्रियतरा भुवि अध्येष्यते च यः इमं धर्मम्यं संवादम् ज्ञानयज्ञेन तेनहम् इष्टः स्यामिति मे मतिः धावान् अनसूया च शृणुयात्
अर्हसपि मुक्तः शुभान्।